श्रीविश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्रौदन्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद्भयागते दैवभूतात्मकर्मभ्यो नारायणमय पुमान् पादयो जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत् नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यं गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमोदनी शकारं तु भ्रुवोर्मध्ये णकारं शिखया न्यसेत् वेकारं नेत्रयोर्युञ्ज्यान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्देश्य मन्त्रमूर्तेर्भवेद्बुधः सविसर्गं फडन्तं तत्सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमां ध्यायेध्येयं षट्शक्तिभिर्युतम् विद्या तेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरेर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापपासान् दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पासात् स्थलेषु मायावटुवामनो व्यात्रिविक्रम खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभु पायान् नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्यपतंश्च गर्भाः रक्षत्वसो माध्वनि यज्ञकल्प स्वदं श्रयोन्नीतधरो वराहः रामो त्रिकोटेष्वथ विप्रवासे स लक्ष्मणो व्याध्वरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान्नारायण पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथ पायाद्गुणेश कपिल कर्मबन्धात् सनत्कुमारोऽवतु कामदेवाधयाननु मां पथि देवहेलनात् देवशिवर्यः पुरुषात् जनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्याद्वन्द्वाद्भयादृषभो निश्चितात्मा यज्ञश्च लोकादवतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कलिः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्दासङ्गवमात्तवेणुः नारायण प्राज्ञमुदात्तशक्तेर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषे केशवुदात्थ रात्रे निषेध एकोऽवतु पद्मनाभः श्रीवत्सधाम पररात्र ईश प्रत्यूष ईशोऽसिधरो जनार्दनः